पूजा पाठ, धर्म कर्म, अध्यात्म, रामायण, गीता, भागवत स्तोत्रों के मूल पाठ को श्रवण करने के लिए जुड़े हमारे इस चैनल से। ओम नमो भगवते वासुदेवाय। अथाष्टमोऽध्यायः। श्रीमद्भागवत महापुराण के चतुर्थ स्कंध के अष्टम अध्याय के मूल पाठ को श्रवण करें। मैत्रेय उवाच शनकाद्यानारदश्चर्यभुरसोरुणिर्यतिः नैते ग्रहान् ब्रह्मसुता ह्याससंयोद्धरेत सः म्रसा धर्मस्य भार्यासीत् दम्भं मायां च शत्रुहन् असूतमिथुनं तत्तु निरतिर्जगते प्रजः तयोः समभवल्लोभो निकृतिश्च महामते ताभ्यां क्रोधश्च हिंसाञ्च यदुरुक्तिः स्वसा कलिः दुरुक्तौ कलिराधत्त भयं मृत्युं च सत्तमो ततोश्च मिथुनं जज्ञे यातना निरयस्तथा संग्रहेण मयाख्यातः प्रतिसर्गस्तवानघ त्रिश्रुत्यैतत्पुमान् पुण्यं विधुनोत्यात्मनोमलम् अथातः कीर्तये वंशं पुण्यकीर्ते कुरुद्वः स्वायम्भुवस्यापि मनोर्हरेरसांस जन्मनः प्रियव्रतोत्तानपादो सतरूपापतेः सुतौ वासुदेवस्य कलया रक्षायां जगतः स्थितौ जाये उत्तानपादस्य सुनीतिः सुरुचिस्तयोः सुरुचिः प्रेयसी पत्नीर्नेतरायत्सुतो ध्रुवः एकदा सुरुचे पुत्र मंगमारोप्य लालयन् उत्तमं नारु रुक्षन्तं ध्रुवं राजाभ्यनन्दत तथा चिकीर्षमाणं तं सपत्न्यास्तनयं ध्रुवं सुरुचिः शृण्वतो राज्ञः सेर्यमाहाति गर्विता नवत्सरपतेधिष्णं भमानारोढुमर्हति न गृहीतो मया यस्त्वं कुक्षावपि नृपात्मजः बालोऽसि वत्नात्मानो मन्यस्त्रीगर्भसम्भृतं नूनं वेद भवान् यस्य दुर्लभेऽर्थे मनोरथः तपसाराध्य पुरुषं तस्यैवानुग्रहेण मे गर्भेस्त्वं साधयात्मानं यदीक्षसि नृपासनं मैत्रेय उवाच मातुः सपत्न्याः सदुरुक्तिविद्वः स्वसन्रुखादण्डहतो यथा हि हित्वा मिखन्तं पितरं सन्नवाचं जगाम मातुः प्रवृदन् सकाशं तं निःश्वसन्तं स्फुरिताधरोष्ठं सुनीतिरुत्सङ्ग उदुह्य बालं निशम्य तत्पौरमुखान्नितान्तं सविव्यथे यद्गदितं सपत्न्या सोत्स्यज्य धैर्यं विललापशोको दावाग्निना दावलतेव बाला वाक्यं सपत्न्या स्मरति सरोज श्रियादृशावास्पलवास्पकलामुपाह दीर्घं स्वसन्ति व्रजिनस्य पारो मपश्यति बालकमाह बाला महामंगलम तात परे सुमस्थाम भुंक्ते जनो यत् परदुःखदस्तत्
सत्यं सुरुच्याभिहितं भवान्मे यद्दुर्भगाया उदरे गृहीतः स्तन्नेन वृद्धस्य विलज्यते याम् भारेति आबोढुमिडस्पतिर्माम् अतिष्ठ तत्तात् विमसरस्त्व मुक्तं समात्रापि यदव्यलीकम् आराधयादोक्षजपादपद्मम् यदीक्षसे श्वासनमुत्तमो यथा यस्याङ्गिघ्रपद्मं परिचर्य विश्वं विभावनायात् गुणाभिपत्तेः अजोधतिष्ठत् खलु पारमेष्ठ्यं पदं जितात्मश्वसनाभिवन्द्यं तथा मनुर्वो भगवान् पितामहो यमेकमत्या पुरदक्षिणैर्मखैः इष्टवाभिपेदे दुर्वापमन्यतो भौमं सुखं दिव्यमथापवर्यं तमेव वत्साश्रयभृत्यवत्सलं मुमुक्षिभिर्व्रज्ञपदाब्जपद्वतिम् अनन्यभावे निजधर्मभाविते मनस्यवस्थाप्य भजस्व पूरुषम् नान्यं ततः पद्मपलासलोचनाद् दुःखक्षिदं ते मृगयामि कञ्चन यो मृग्यते हस्तगृहीत पद्मया श्रियेतरैरङ्ग विमाग्यमालया मैत्रेय उवाच एवं संजल्पितं मातुराकर्ण्यार्थागमं वचः सन्नियम्यात्मनात्मानं निश्चकाक्राम पितुः पुरात् नारदस्तुदुपाकर्ण्ये ज्ञात्वा तस्य चिकीर्षितं स्पृष्टया मूर्धन्यग्नेन पाणिना प्राह विस्मितः अहो तेजः क्षत्रियाणां मानभङ्गं रसम्यताम् बालोऽप्ययं हृदा धत्ते यत्स मातुरसद्वचः नारद उवाच नाधुनाप्यवमानं ते सम्मानं वापि पुत्रको लक्ष्याम्यः कुमारस्य सक्तस्य क्रीडनादिषु विकल्पे विद्यमानेऽपि न ह्यसन्तोषहेतवः पुंसो मोहमृते भिन्ना यल्लोके निजकर्मभिः परितुष्येत् यस्तात् तावन्मात्रेण पुरुषः दय्योपसादितं यावत् दिवीक्षणेश्वर गतिं बुधः अथ मात्रोपदिष्टेन योगेनाबरुरुत्ससि यत्प्रसादं स वै पुंसां दुराराध्यो मतो मम मुनयः पदवीं यस्य निसंगे नुरो जन्मभिः न विदुर्मृगयन्तोऽपि तीव्रयोगसमाधिना अतो निवर्ततामेखो निर्बन्धस्तव निष्फलः यतिष्यति भवान् काले श्रेयसां समुपस्थिते यस्य यद्दैव विहितं सतेन सुखदुःखयोः आत्मानं तोषयन् देहि तमसः पारमृक्षति गुणाधिकान् मुदं लिप्से दनुक्रोशं गुणाधमात् मैत्रीं समानादन्वीक्षेन् तापैरभिभूयते ध्रुव उवाच सोऽयं समो भगवता सुखदुःखतात्मनां दर्शितः कृपया पुंसां दुर्दशोऽस्मद्विधैस्तु यः अथापि मे विनीतस्य छात्रं घोरमुपेयुखः सुरुचादुर्वचनो बाणार्णुभिन्ने श्रयते हृदि पदं त्रिभुवनोत्कृष्टं
जिगीषोः साधुवर्श्रमे ब्रूम्यस्मिन् पितृभिर्बृहमन् नैरप्यनधिष्ठितं नूनं भमान् भगवतो योऽङ्गजः परमेष्ठिनः वितुदन्नटते वीणां हितार्थं जगतोर्कवत् मैत्रेय उवाच इत्युदाहृतमाकर्ण्य भगवान्नारदस्तदा प्रीतः प्रत्याहतं बालं सद्वाक्यमनुकम्पया नारद उवाच जनन्या विहितः पन्था स वै श्रेयसस्य ते भगवान् वासुदेवस्तं भज तत्प्रवणात्मना धर्मार्थकाममोक्षाख्यं य इच्छेच्छेयम् आत्मनः एकमेव हरेस्तत्र कारणं पादसेवनं तत्तात् गच्छ भद्रं ते यमुनायास्तटं शुचिः पुण्यं मधुबनं यत्र सानिध्यं नित्यदा हरे स्वात्वानुशवनं यस्मिन् कालिन्द्याः सलिले शिवे कृत्योचितानि निवसन्नात्मनः कल्पितासनः प्राणायामेन तीव्रतया घ्राणेन्द्रियमनोमलं शनैर्विदस्याभिध्यायेन् मनसा गुरुणा गुरुं प्रसादाभिमुखं सस्वत् प्रसन्नवदने क्षणं सुनासं सुभ्रुवं चारुकपोलं सुरसुन्दरं तरुणं रमणीयाङ्गो मरुणोष्टे क्षणाधरं प्रणताश्रयणं रमणं शरण्यं करुणार्णवं श्रीवत्साङ्गं घनश्यामं पुरुषं वनमालिनं शङ्खचक्रगदा पद्मैर्भिव्यक्तचतुर्भुजं किरीटिनं कुण्डलिनं केयूरवलयान्वितं कौस्तुभाभरणग्रीवं पीतकौशेयवाससं काञ्चीकलापपर्यन्तं लसत्काञ्चननूपुरं दर्शनीयतमं शान्तं मनोनयनवर्धनं पद्भ्यां नखमाणिश्रेण्यां बिलसद्भ्यः समर्चतां हृतपद्मकर्णिकार्धिस्नमाक्रम्यात्मन्यवस्थितं स्मयमानाभिध्यायेत्सानुरागावलोकनं नियतेनैकभूतेन मनसा वरदर्शभम् एवं भगवतो रूपं सुभद्रं ध्यायतो मनः निवृत्त्या परया तूष्णं सम्पन्नं न निवर्तते जाप्यश्च परमो गुह्यं श्रूयतां ते नृपात्मजो यं सप्तरातं प्रपठन् पुमान् पश्यति खेचरान् ॐ नमो भगवते वासुदेवाय मन्त्रेणानेन देवस्य कुर्याद्द्रव्यमयीं बुधः सपर्या विविधैर्द्रव्यैर्देशकालविभागवित् सलिलैः शुचिभिर्माल्यैर्वन्यैर्मूलफलादिभिः सस्तङ्गाङ्कुरासुकैश्चार्चेतुत्तलस्या प्रेया प्रभुं लब्ध्वा द्रव्यमयीमर्चा छित्त्यम्ब्यादिषुवार्चयेत् आभृत्यात्मा मुनिः शान्तो यत् वाङ्मितवन्यभुक् स्वेच्छावताराश्चरितैर्चिन्त्यं निजमायया करिष्यत्युत्तमश्लोकमस्तध्यायेद् धृताङ्गमं परिचर्या भगवतो यावत्यः पूर्वसेविताः तां मन्त्रहृदयेनैव प्रयुज्यान्मन्त्रमूर्तये एवं कायेन मनसा वचसा च मनोगतां परिचर्यमाणो भगवान् भक्तिमत्परिचर्यया पुंसाममायिना सम्यग् भजतां भाववर्धनः श्रेयोऽधिसत्यभिमतं यद्धर्मादिषु देहिनां
विरक्तश्चेन्द्रियरतो भक्ति योगेन भूयसा तम निरंतर भावेन भजेताध्वा विमुक्तये इत्युक्तस्त्वं परिक्रम्य प्रणम्य च नृपार्भकः ययौ मधुबनं पुण्यं हरेश्चरणचर्चितं तपोवनं गते तस्मिन् प्रविष्टो अन्तःपुरं मुनिः अर्हितार्हणज्ञो राज्ञा सुखासीन उवाच तं नारद उवाच राजन् किं व्यायसे दीर्घं मुखेन परिशुष्यता किं वा नरिष्यते कामो धर्मो वार्थेन संयुतः राजौवाच सुतो मे बालको ब्रह्मन् स्त्रैणेनाकरुणात्मना निर्वासितः पंचवर्षः सह मात्रा महान् कविः अप्यनाथं वने ब्रह्मन् मस्माद्यन्तर्भकं व्रकाः श्रान्तं शयानं क्षुदितं परिम्लानो मुखाम्बुजम् अहो मे बत दौरात्मं स्त्रीजितस्योपधारय योऽङ्कं प्रेम्णारुरुक्षन्तं नाभ्यनन्दमसत्तमः नारद उवाच मामाशुचः सतनयं देवगुप्तं विशाम्पते तत्प्रभावविज्ञाय प्रावृत्यन्ते यद्यशो जगत् सुदुष्करं कर्म कृत्वा लोकपालैरपि प्रभु एषत्यचिरतो राजन् यशो विपुलयस्त्वया मैत्रेय उवाच इति देवर्षिणा प्रोक्तं विसूत्र्य जगतीपतिः राजलक्ष्मीमनादृत्य पुत्रमेवान्वचिन्तयत् तत्राभिषिक्तः प्रेतस्तामुपोष्य विभावरीं समाहितः पर्यचरद्रस्वा देशेन पूरुषम् त्रिरातान्ते कपित्थवदरासनः आत्मवृत्तिनुसारेण मासं निन्येऽर्चयन् हरिं द्वितीयं च तथा मासं षष्ठेर्भको दिने तृणपर्ण्यादिभिः शीर्ष्णैः कृतान्नोऽभ्यर्चयद्विभुम् तृतीयं चानयन्मासं नवमे हनि अभ्यक्षोत्तमश्लोकं मुपादात्मनमाधिनाम् चतुर्थमपि वै मासं द्वादशे हनि वायुभक्षोजितश्वासो ध्यायन् देवमधारयत् पंचमे मासेऽनुप्राप्ते जितश्वासो नृपात्मजः ध्यायन् पद्मपदैकेन तस्थोस्ताणुरिवाचलः सर्वतो मनयाकृष्य हृतिभूतेन्द्रियाय स्वयं ध्यायन् भगवतो रूपं नाद्राक्षीत् किञ्चनापरम् आधारं महदादीनां प्रधानपुरुषेश्वरं ब्रह्मधारयमाणस्य त्रयो लोकाश्च कंपिरे यदैकपादेन स पार्थिवार्भको स्तस्थौ तदङ्गुष्ठनिपीडितामहि न नाम तत्रार्धमिभेन्द्रधिष्ठिता तरीव सभ्येतरतः पदे पदे तस्मिन् भिदिध्यायति विश्वमात्मनो द्वारं निरुध्या सुमनन्यया धिया लोकाः निरुक्षब्बासनिपीडिता भृशम् सलोकपाला शरणं ययुर्हरिं देवावुचुः नैवं विदामो भगवान् प्राणरोधं चचार चरस्याखिल सत्त्वधाम्नः विदेहि तन्नो ब्रजिनादिमोक्षं प्राप्ता वयं त्वां शरणं शरण्यं भगवानोवाच मा भैष्टं बालं तपसो दुरत्यया निवर्तयिष्ये प्रतियात् स्वधामो यतो हि वः प्राण निरोध आसी दौत्तानपादिर्मयि संगतात्मा। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थी स्कंधे ध्रुव चरित्रे अष्टमोऽध्यायः।
बोलिए वृंदावन बिहारी लाल की जय।